शक्रेण संयति हतोऽपि बलिर्महात्मा शुक्रेण जीविततनुः प्रतिवर्तितोष्मा विक्रान्तिमान् भयनिलीनसुरां त्रिलोकीं चक्रे वशे स तव चक्रमुखादभीतः पुत्रार्तिदर्शनवशाददितिर्विषण्णा तं काश्यपं निजपतिं शरणं प्रपन्ना त्वत्पूजनं तदुदितं हि पयोव्रताख्यं स्वाद्वादशाहमचरत् त्वयि भक्तिपूर्ण तस्यावधौ त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुजवपुः स्वयमाविरासीः नम्राञ्चतामिह भवत्तनयो भवेयम् गोप्यं मदीक्षणमिति प्रलपन्नयासीः त्वं काश्यपे तपसि सन्निदधत्तदानीं प्राप्तोऽसि गर्भमुदिते प्रणुतो विधात्रा प्रासूत च प्रकट वैष्णव दिव्यरूपम् साद्वादशी श्रवण पुण्यदिने भवन्तम् पुण्याश्रमं तमभिवश्यति पुष्पवर्षैः हर्षाकुले सुरकुले कृततूर्यघोषे बद्ध्वाञ्जलिं जय जयेति नुतः पितृभ्याम् त्वं त्वत्क्षणे पटुतमं वटुरूपमादाः तावत् प्रजापतिमुखैरुपनीयमौञ्जी दण्डाजिनाक्षवलयादभिरच्यमाणः देदीप्यमानवपुरीश कृताग्निकार्यः त्वं प्रास्थिता बलिगृहं प्रकृताश्वमेधम् गात्रेण भावि महिमोचित गौरवं प्राक् व्यावृण्णत्वेव धरणीं चलयन्नयासीः छत्रं परोष्मतिरणार्तमिवादधानो दण्डं च दानवजनेष्विव सन्निधातुम् तां नर्मदोत्तरतटे हयमेधशालाम् आसेदुषि त्वयि रुचा तव रुद्धनेत्रैः भास्वान् किमेष दहनोऽनु सनत्कुमारो योगीनुकोऽयमिति शुक्रमुखैष शङ्के आनीतमाशु भृगुभिर्महसा विभूत्यैः स्वां रम्यं रूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुकृती परिणिज्य पादौ तत्तोऽयमन्वद्रुतमूर्धनि तीर्थतीर्थम् प्रह्लादवंशजतय क्रतुभिर्द्विजेषु विश्वासतो नु तदिदं दितिजोऽपि लेभे यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यम् सत्वं विभो गुरुपुरालय पालयेताः सत्वं विभो गुरुपुरालय पालयेताः शक्रेण संयति हतोऽपि बलिर्महात्मा शुक्रेण जीविततनुः प्रतिवर्तितोष्मा